अथ श्रीगुर्वष्टोत्तरशतनामस्तोत्रम्। गुरुर्गुणवरो गोप्ता गोचरो गोपतिप्रियः गुणी गुणवतां श्रेष्ठो गुरूणां गुरुरव्ययः। जेता जयन्तो जयदो जीवो नन्तो जयावहः। आङ्गीरसोऽध्वरासक्तो विविक्तोऽध्वरकृत्परः। वाचस्पतिर्वशीवश्यो वरिष्ठो वाग्विचक्षणः। चित्तशुद्धिकरः श्रीमान् चैत्रश्चित्रशिखण्डिजः। बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः। सुराचार्यः सुराराध्यः सुरकार्यहितं करः। गीर्वाणपोषको धन्यो गीष्पतिर्गिरिशो नखः। धीवरोधिषणो दिव्यभूषणो देवपूजितः। धनुर्धरो दैत्यहन्ता दयासारो दयाकरः। दारिद्र्यनाशको धन्यो दक्षिणायनसम्भवः। धनुर्मीनाधिपो देवो धनुर्बाणधरो हरिः। आङ्गीरसाब्दसञ्जातः आङ्गीरसकुलोद्भवः। सिन्धुदेशाधिपो धीमान् स्वर्णवर्णश्चतुर्भुजः। हेमाङ्गदो हेमवपुर्हेमभूषणभूषितः। पुष्यनाथः पुष्यरागमणिमण्डनमण्डितः। काशपुष्पसमानाभः कलिदोषनिवारकः। इन्द्राधिदेवो देवेशो देवताभीष्टदायकः। असमानबलः सत्त्वगुणसम्पद्विभासुरः। भूसुराभीष्टदो भूरियशः पुण्यविवर्धनः। धर्मरूपो धनाध्यक्षो धनदो धर्मपालनः। सर्ववेदार्थतत्त्वज्ञः सर्वापद्विनिवारकः। सर्वपापप्रशमनः स्वमतानुगतामरः। ऋग्वेदपारगो वृक्षराशिमार्गप्रचारकः। सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः। सर्वागमज्ञः सर्वज्ञो सर्ववेदान्तविद्वरः। ब्रह्मपुत्रो ब्राह्मणेशो ब्रह्मविद्याविशारदः। समानाधिकनिर्मुक्तः सर्वलोकवशंवदः। ससुरासुरगन्धर्ववन्दितः सत्यभाषणः। नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः। नमस्तेऽनन्तसामर्थ्यवेदसिद्धान्तपारगः। सदानन्द नमस्तेऽस्तु नमः पीडाहराय च। नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे। नमो द्वितीयरूपाय लम्बकूर्चाय ते नमः। नमः प्रहृष्टनेत्राय विप्राणां पतये नमः। नमो भार्गवशिष्याय विपन्नहितकारिणे। नमस्ते सुरसैन्यानां विपत्तित्राणहेतवे। बृहस्पतिः सुराचार्यो दयावान् शुभलक्षणः। लोकत्रयगुरुः श्रीमान् सर्वपः सर्वतो विभुः। सर्वेशः सर्वदा पृष्ठः सर्वगः सर्वपूजितः। अक्रोधनो मुनिश्रेष्ठो नीतिकर्ता जगत्पिता। विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः। भूर्भुवो धनदाता च भर्ता जीवो महाबलः। बृहस्पतिः काश्यपेयो दयावान् शुभलक्षणः। अभीष्टफलदः श्रीमान् शुभग्रह नमोऽस्तु ते। बृहस्पतिः सुराचार्यो देवासुरसुपूजितः। आचार्यो दानवारिश्च सुरमन्त्री पुरोहितः। कालज्ञः कालऋग्वेत्ता चित्तगश्च प्रजापतिः। विष्णुकृष्णस्तथा सूक्ष्मः प्रतिदेवोज्ज्वलग्रहः। इति श्रीगुर्वष्टोत्तरशतनामस्तोत्रम्।